द्वादशस्कन्धपरिच्छेदमु तोम्बैयेडव दशकम् उत्तमभक्तिप्रार्थना मार्कण्डेयोपाख्यानमुत्रैगुण्याद्भिन्नरूपं भवति हि ही भुवने हीनमध्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्मचाहारभेदाः तत्क्षेत्रत्वन्निषेवादि तु यदिह पुनस्तत्परं तत्तु सर्वं प्राहुर्नैर्घुण्यनिष्टं तदनुभजनतो मंशुसिद्धो भवेयं त्वय्येवन्यस्तचित्तसुखमयि विचरन् सर्वचेष्टास्त्वदर्धम् भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् दास्यो विप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमानस्पर्धासुयादिदोष सततमखिलभूतेषु सम्पूजये त्वाम् त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिं कुर्वन्ैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयं त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव भक्तिमार्गं मनोज्ञं तं चैनं भक्तियोगं द्रढयितु मयि मे साध्यमारोग्यमायुः धिष्ठ्या तत्रापि सेव्यं तव चरणमहोभयेषजायेव दुग्धम् मार्कण्डेयो हि पूर्वं गणकनिगदितद्वादशाब्दायुरुच्चैः सेवेत्वा वत्सरं त्वां तव भटनिवहैद्रावयामासमृत्युं मार्कण्डेयाश्चिरायुः सखलु पुनरपि त्वत्परः पुष्पभद्रातीरे निन्ये तपस्यन्नलसुखरतिः षट् तु मन्वन्तराणि देवेन्द्रः सप्तमस्तं सुरयुवतिमरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैर्नतु पुनरशकत्वज्जनं निर्जयेत्कः प्रीत्या नारायणाख्या स्वमथ नरसकः प्राप्तवानस्य पार्श्वं तुष्ट्यातोष्णूयमानस्सतु विविधवरैर्लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल न्तरात्मा माया दुःखा मृगयते नूनमाश्चर्यहेतोः या ते त्वय्याशुवाता कुलजलदगलत्तो य पूर्णातिघूर्णत् सप्ता नूराशिमग्ने जगति स तु जले सम्भ्रमन् वर्षकोटिः दीनप्रैशिष्टदूरे वटदलशयनं कञ्चिदाश्चर्यपालं त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकम् दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतः स्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् विष्टपौघं भूयोऽपि श्वासवातैः बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोदा पिहिततनो स्वाश्रमे प्राग्वदासीत् गौर्या सार्धं तदग्रे पुरभिदथ गतस्त्वत्प्रियप्रेक्षणार्थी सिद्धानिवास्य दत्त्वा स्वयमयमजरामृत्युतादीन् एवं त्वत्सेवयैव स्मररि स प्रीयते येन तस्मात् मूर्तित्रयात्मकस्त्वं ननु सकलनीयं ते ते सुव्यक्तमासीत् त्रिंशेस्मिन् सत्यलोके विधिहरिपुरभिन्मन्दिराण्यूर्ध्वमूर्ध्वं तेभ्योऽप्यूर्ध्वं तु मायाविकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वं कारणाम्भस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सचिद् ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात् उत्तमभक्तिप्रार्थना मार्कण्डेयोपाख्यानमु अनु तम्बति एडव दशकं समाप्तं नारायण नारायणगोविन्द श्रीमन्नारायण नारायणगोविन्द नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द